ॐ ऋषिरुवाच ॐ ऋषिरुवाच ॐ ऋषिरुवाच ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये शक्रादयः सुरगणा निहतेति वीर्ये शक्रादयः सुरगणा निहतेति वीर्ये शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या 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 तां तुष्टुवुः प्रणतिनम्रशिरोदरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः. We'll do the first one again. So this follows a tune and because they are 4-line shlokas. So we will follow this even during the Parayana. शक्रादयः सुरगणा निहतेति वीर्ये शक्रादयः सुरगणा निहतेति वीर्ये. Do you want me to say 3 times? Two times. शक्रादयः सुरगणा निहतेति वीर्ये शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तस्मिन् दुरात्मनि सुरारिबले च देव्या तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनम्रशिरोदरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः देव्या यया ततमिदं जगदात्मशक्त्या देव्या यया ततमिदं जगदात्मशक्त्या देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्ति समूहमूर्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकाम् अखिलदेवमहर्षिपूज्याम् तामम्बिकाम् अखिलदेवमहर्षिपूज्याम् तामम्बिकाम् अखिलदेवमहर्षिपूज्याम् भक्त्या नतास्म विदधातु शुभानि सान्नः भक्त्या नतास्म विदधातु शुभानि सानः भक्त्या नतास्म विदधातु शुभानि सानः देव्या यया ततमिदं जगदात्मशक्त्या देव्या यया ततमिदं जगदात्मशक्त्या देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या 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 तामम्बिकामखिलदेवमहर्षिपूज्याम् तामम्बिकाम् अखिलदेवमहर्षिपूज्याम् तामम्बिकाम् अखिलदेवमहर्षिपूज्याम्
भक्त्या नतास्म विदधातु शुभानि सा नः। भक्त्या नतास्म विदधातु शुभानि सा नः। भक्त्या नतास्म विदधातु शुभानि सा नः। यस्याः प्रभावमतुलं भगवाननन्तो। यस्याः प्रभावमतुलं भगवाननन्तो। यस्याः प्रभावमतुलं भगवाननन्तो। ब्रह्माहरश्च न हि वक्तुमलं बलं च। ब्रह्माहरश्च न हि वक्तुमलं बलं च। ब्रह्माहरश्च न हि वक्तुमलं बलं च। सा चण्डिका किल जगत्परिपालनाय। सा चण्डिकाखिलजगत्परिपालनाय। सा चण्डिकाखिलजगत्परिपालनाय। नाशाय चाशुभभयस्य मतिं करोतु। नाशाय चाशुभम नाशाय चाशुभभयस्य मतिं करोतु। नाशाय चाशुभभयस्य मतिं करोतु। यस्याः प्रभावमतुलं भगवाननन्तो। यस्याः प्रभावमतुलं भगवाननन्तो। यस्याः प्रभावमतुलं भगवाननन्तो। ब्रह्माहरश्च न हि वक्तुमलं बलं च। ब्रह्माहरश्च न हि वक्तुमलं बलं च। ब्रह्माहरश्च न हि वक्तुमलं बलं च। वक्तुं ब्रह्माहरश्च न हि वक्तुमलं बलं च। ब्रह्माहरश्च न हि वक्तुम् अलं बलं च। ब्रह्माहरश्च न हि वक्तुम् अलं बलं च। सा चण्डिका किल जगत्परिपालनाय। सा चण्डिकाखिलजगत्परिपालनाय। सा चण्डिकाखिलजगत्परिपालनाय। नाशाय चाशुभभयस्य मतिं करोतु। नाशाय चाशुभभयस्य मतिं करोतु। नाशाय चाशुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। तां त्वां नतास्म परिपालय देवि विश्वम्। तां त्वां नताः परिपालय देवि विश्वम्। तां त्वां नताः परिपालय देवि विश्वम्। तां Nataha and sma will become natasma. It should be read as one word. Natasma paripalaya devi vishwam. तां त्वां नताः परिपालय देवि विश्वम्। तां त्वां नताः परिपालय देवि विश्वम्। Ya Shri Swayam. The Shri should be Dirgam. Ya Shri Swayam. So Shri, the Visargam and the Is will join. Ya Shri Swayam Sukratinam Bhavaneshwalakshmi. या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। तां त्वां नतास्म परिपालय देवि विश्वम्। तां त्वां नताः परिपालय देवि विश्वम्।
तां त्वां नताः स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्य मे तत् किं वर्णयाम तव रूपमचिन्त्य मे तत्। किं वर्णयाम तव रूपमचिन्त्य मे तत्। किं चातिवीर्यमसुरक्षयकारि भूरि किं चातिवीर्यमसुरक्षयकारि भूरि। किं चातिवीर्यमसुरक्षयकारि भूरि। किं चाहवेषु चरितानि तवातियानि किं चाहवेषु चरितानि तवातियानि। किं चाहवेषु चरितानि तवातियानि। सर्वेषु देव्यसुरदेवगणादिकेषु सर्वेषु देव्यसुरदेवगणादिकेषु। सर्वेषु देव्यसुरदेवगणादिकेषु। किं वर्णयाम तव रूपमचिन्त्य मे तत् किं वर्णयाम तव रूपमचिन्त्य मे तत्। किं वर्णयाम तव रूपमचिन्त्य मे तत्। किं चातिवीर्यमसुरक्षयकारि भूरि किं चातिवीर्यमसुरक्षयकारि भूरि। किं चातिवीर्यमसुरक्षयकारि भूरि। किं चाहवेषु चरितानि तवातियानि किं चाहवेषु चरितानि तवातियानि। किं चाहवेषु चरितानि तवातियानि। सर्वेषु देव्यसुरदेवगणादिकेषु सर्वेषु देव्यसुरदेवगणादिकेषु। सर्वेषु देव्यसुरदेवगणादिकेषु। हेतुः समस्तजगतां त्रिगुणापि दोषैर् हेतुः समस्तजगतां त्रिगुणापि दोषैर्। हेतुः समस्तजगतां त्रिगुणापि दोषैर्। न ज्ञायसे हरिहरादिभिरप्यपारा न ज्ञायसे हरिहरादिभिरप्यपारा। न ज्ञायसे हरिहरादिभिरप्यपारा। सर्वाश्रयाखिलमिदं जगदंशभूत सर्वाश्रयाखिलमिदं जगदंशभूत। सर्वाश्रयाखिलमिदं जगदंशभूत। मव्याकृता हि परमा प्रकृतिस्त्वमाद्या मव्याकृता हि परमा प्रकृतिस्त्वमाद्या। मव्याकृता हि परमा प्रकृतिस्त्वमाद्या। हेतुः समस्तजगतां त्रिगुणापि दोषैर् हेतुः समस्तजगतां त्रिगुणापि दोषैर्। हेतुः समस्तजगतां त्रिगुणापि दोषैर्। न ज्ञायसे हरिहरादिभिरप्यपारा न ज्ञायसे हरिहरादिभिरप्यपारा। न ज्ञायसे हरिहरादिभिरप्यपारा। सर्वाश्रयाखिलमिदं जगदंशभूत सर्वाश्रयाखिलमिदं जगदंशभूत। सर्वाश्रयाखिलमिदं जगदंशभूत। मव्याकृता हि परमा प्रकृतिस्त्वमाद्या मव्याकृता हि परमा प्रकृतिस्त्वमाद्या। मव्याकृता हि परमा प्रकृतिस्त्वमाद्या। यस्याः समस्तसुरता समुदीरणेन यस्याः समस्ता सुरता समुदीरणेन। समस्ता यस्या यस्याः समस्तसुरता यस्याः समस्तसुरता समुदीरणेन। यस्याः समस्तसुरता समुदीरणेन। तृप्तिं प्रयाति सकलेषु मखेषु देवि तृप्तिं प्रयाति सकलेषु मखेषु देवी। तृप्तिं प्रयाति सकलेषु मखेषु देवी। स्वाहासि वै पितृगणस्य च तृप्तिहेतुर् स्वाहासि वै पितृगणस्य च तृप्तिहेतुर्। स्वाहासि वै पितृगणस्य च स्वाहासि वै पितृगणस्य च तृप्तिहेतुर्। So for the third, don't give more stress.
स्वाहा शिवै पितृगणस्य नो पितृ सो पितृगणस्य च तृप्तिहेतुर् स्वाहा शिवै पितृगणस्य च तृप्तिहेतुर् स्वाहा शिवै पितृगणस्य च तृप्तिहेतुर् उच्चार्यसे त्वमत एव जनैः स्वधा च उच्चार्यसे त्वमत एव जनैः स्वधा च उच्चार्यसे त्वमत एव जनैः स्वधा च यस्यास् यस्याः समस्तसुरता समुदीरणेन यस्याः समस्ता सुरता समुदीरणेन यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवि तृप्तिं प्रयाति सकलेषु मखेषु देवी तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुर् स्वाहा शिवै पितृगणस्य च तृप्तिहेतुर् स्वाहा शिवै पितृगणस्य च तृप्तिहेतुर् उच्चार्यसे त्वमत एव जनैः स्वधा च उच्चार्यसे त्वमत एव जनैः स्वधा च उच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः Indriya is dri small, so suni abhyasyase suniyatendriya tattvasaraihi अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर् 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 विद्यासि सा भगवती परमाहि देवी विद्यासि सा भगवती परमाहि देवी विद्यासि सा भगवती परमाहि देवी शब्दात् did we do this 2 times? नो नो गुरुजी या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर् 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 विद्यासि सा भगवती परमाहि देवी विद्यासि सा भगवती परमाहि देवी विद्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमलर्घ्यजुषान्निदानम् शब्दात्मिका सुविमलर्गजुषां निधानम् सुविमलर्घ्यजुषां निदानम् सुविमल अर्घ्य जुषां निदानम् शब्दात्मिका सुविमलर्घ्यजुषान्निदानम् शब्दात्मिका सुविमलर्घ्यजुषां निधानम् शब्दात्मिका सुविमलर्घ्यजुषां निधानम् शब्दात्मिका सुविमलर्घ्यजुषां निधानम् उद्गीतरम्यपदपाठवताञ्च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् देवित्रयी भगवती भवभावनाय देवित्रयी भगवती भवभावनाय
देवित्रयी भगवती भवभावनाय देवित्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री शब्दात्मिका सुविमलर्घ्यजुषान्निदानम् शब्दात्मिका सुविमलर्घ्यजुषां निधानम् शब्दात्मिका सुविमलर्घ्यजुषां निधानम् उद्गीतरम्यपदपाठवताञ्च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् उद्गीतरम्यपदपाठवतां च साम्नाम् देवित्रयी भगवती भवभावनाय देवित्रयी भगवती भवभावनाय देवित्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री वार्तासि सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिता किल शास्त्रसारा मेधासि देवि विदिता किल शास्त्रसारा मेधासि देवि विदिता किल शास्त्रसारा दुर्गासि दुर्गभवनसागरनौरसङ्गा दुर्गासि दुर्गभवसागरनौरसङ्गा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कैटभारिहृदयैककृतादिवासा श्रीः कैटभारिहृदयैककृताधिवासा श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौळिकृतप्रतिष्ठा गौरी त्वमेव शशिमौळिकृतप्रतिष्ठा गौरी त्वमेव शशिमौळिकृतप्रतिष्ठा मेधासि देवि विदिता किल शास्त्रसारा मेधासि देवि विदिताखिलशास्त्रसारा मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा दुर्गासि दुर्गभवसागरनौरसङ्गा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कैटभारिहृदयैककृतादिवासा श्रीः कैटभारिहृदयैककृताधिवासा श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौळिकृतप्रतिष्ठा गौरी त्वमेव शशिमौळिकृतप्रतिष्ठा गौरी त्वमेव शशिमौळिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहा ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् बिम्बानुकारि कनकोत्तमकान्तिकान्तम् बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहासममलं परिपूर्णचन्द्र ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् बिम्बानुकारि कनकोत्तमकान्तिकान्तम् बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण वक्त्रं विलोक्य सहसा महिषासुरेण
दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराळम् दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराळम् दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराळम् उद्यच्छशाङ्कसदृशच्च वियन्न सद्यः उद्यत् उद्यत् शशाङ्क च शाङ्क च छत्री च and शाङ्क उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः all the chas उद्यत् are छत्री chas छत्री वाला च उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः उद्यच्छ ओके उद्यच्छशाङ्कसदृशच्च वियन्न सद्यः उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रम् प्राणान् ममोच महिषस्तदतीव चित्रम् प्राणान् मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन कैर्जीव्यते हि कुपितान्तकदर्शनेन कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय the second time we didn't do it, right? दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराळम् दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराळम् दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराळम् उद्यच्छशाङ्कसदृशच्च वियन्न सद्यः उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः उद्यत् शशाङ्क सदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रम् प्राणान् मुमोच महिषस्तदतीव चित्रम् प्राणान् मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन कैर्जीव्यते हि कुपितान्तकदर्शनेन कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय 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 सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि कुलानि is small ni so सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि विज्ञानमेतदधुनैव यदस्तमेत्थन् विज्ञातमेतदधुनैव यतस्तमेतन् विज्ञातमेतदधुनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य नीतं बलं सुविपुलं महिषासुरस्य नीतं बलं सुविपुलं महिषासुरस्य ते some we have to repeat this, right? yes Guruji. देवि प्रसीद परमा भवती भवाय देवि प्रसीद परमा भवती भवाय देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि सद्यो विनाशयसि कोपवती कुलानि विज्ञानमेतदधुनैव यदस्तमेत्थन् विज्ञातमेतदधुनैव यदस्तमेतन् विज्ञातमेतदधुनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य नीतं बलं सुविपुलं महिषासुरस्य
नीतं बलं सुविपुलं महिषासुरस्य. I have a question here. Yeah. So is it Vidnyata or Vidnyana? The. Okay. How is it there in the book? Vijnata. Ta. In my book, in our book. Yeah. Sujata ji, you are referring to which book? No. I thought I heard two versions between the two of you. So I wasn't sure if I Okay. heard. Maybe yeah, it could be me. Because yeah, Vigyatame, sometimes I say Vigyanameta dadunaiva yadastametan. So it is for standardization, let's have it as Vigyatameta dadunaiva yadastametan. Vigyata, is correct. Okay, Guruji. All Got right. Okay. Bonaji, you want to do from 15? It is sammata or it is double ma is there in your book, or how is it? Double ma. Sammata. Okay. Sammata. Okay. Yeah. Te sammata janapadeshu dhanani tesham. Te sammata janapadeshu dhanani tesham. Te sammata janapadeshu dhanani tesham. Tesham yashamsi nacha sidhati bandhuvargah. Tesham yashamsi nacha sidati bandhuvargah. Tesham yashamsi nacha sidati bandhuvargah. Dhanyastayeva nibrutatmaja bhrityadara. धन्यास्तयेव निवृतात्मज भृत्यदारा. धन्यास्तयेव निवृतात्मज भृत्यदारा. धन्यास्तयेव निवृतात्मज भृत्यदारा. येषां सदाभ्युदयदा भवति प्रसन्ना. येषां सदाभ्युदयदा भवति प्रसन्ना. येषां सदाभ्युदयदा भवति प्रसन्ना. ते सम्मता जनपदेषु धनानि तेषाम्. ते सम्मता जनपदेषु धनानि तेषाम्. ते सम्मता जनपदेषु धनानि तेषाम्. तेषां यशांसि न च सीधति बन्धुवर्गः. तेषां यशांसि न च सीदति बन्धुवर्गः. तेषां यशांसि न च सीदति बन्धुवर्गः. धन्यास्तयेव निवृतात्मज भृत्यदारा. धन्यास्तयेव निवृतात्मज भृत्यदारा. धन्यास्तयेव निवृतात्मज भृत्यदारा. येषां सदाभ्युदयदा भवति प्रसन्ना. येषां सदाभ्युदयदा भवति प्रसन्ना. येषां सदाभ्युदयदा भवति प्रसन्ना. धर्म्याणि देवि सकलानि सदैव कर्माणि. धर्म्याणि देवि सकलानि सदैव कर्माणि. धर्म्याणि देवि सकलानि सदैव कर्माणि. यत्यादृतः प्रतिदिनं सुकृती करोति. यत्यादृतः प्रतिदिनं सुकृती करोति. यत्यादृतः प्रतिदिनं सुकृती करोति. यत्यादृतः प्रतिदिनं सुकृती करोति. स्वर्गं प्रयाति च ततो भवति प्रसादाल्. स्वर्गं प्रयाति च ततो भवति प्रसादाल्. स्वर्गं प्रयाति च ततो भवति प्रसादाल्. लोकत्रयेऽपि फलदा ननु देवि तेन. लोकत्रयेऽपि फलदा ननु देवि तेन. लोकत्रयेऽपि फलदा ननु देवि तेन. धर्म्याणि देवि सकलानि सदैव कर्माणि. धर्म्याणि देवि सकलानि सदैव कर्माणि. धर्म्याणि देवि सकलानि सदैव कर्माणि. यत्यादृतः प्रतिदिनं सुकृती करोति. यत्यादृतः प्रतिदिनं सुकृती करोति. यत्यादृतः प्रतिदिनं सुकृती करोति. स्वर्गं प्रयाति च ततो भवति प्रसादाल्. स्वर्गं प्रयाति च ततो भवति प्रसादाल्.
स्वर्गं प्रयाति च ततो भवति प्रसादाल् लोकत्रयेऽपि फलदा ननु देवि तेन लोकत्रयेऽपि फलदा ननु देवि तेन लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तो दुर्गे स्मृता हरसि भीतिम् अशेषजन्तोः दुर्गे स्मृता हरसि भीतिम् अशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि स्वस्तैः स्मृता मतिमतीव शुभां ददासि स्वस्तैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणि का त्वदन्या दारिद्र्य दुःख भयहारिणी का त्वदन्या दारिद्र्य दुःख भयहारिणी का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता दुर्गे स्मृता हरसि भीतिमशेषजन्तोः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि स्वस्तैः स्मृता मतिमतीव शुभां ददासि स्वस्तैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणि का त्वदन्या दारिद्र्य दुःख भयहारिणी का त्वदन्या दारिद्र्य दुःख भयहारिणी का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैर्जगदुपैति सुखं ततैते येभिर्हतैर्जगदुपैति सुखं ततैते येभिर्हतैर्जगदुपैति सुखं ततैते कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि मत्वेति नूनमहितान् विनिहंसि देवि मत्वेति नूनमहितान् विनिहंसि देवि येभिर्हतैर्जगदुपैति सुखं ततैते येभिर्हतैर्जगदुपैति सुखं ततैते येभिर्हतैर्जगदुपैति सुखं ततैते कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि मत्वेति नूनमहितान् विनिहंसि देवि मत्वेति नूनमहितान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रगिणोषि शस्त्रम् सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता
इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी दृष्ट्वैव किं न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम् सर्वासुरा नरिषु यत् प्रहिणोषि शस्त्रम् सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी इत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड यन्नागता विलयं शुमदिन् इट्स् विलय दिन्दु विलयम् अंशु मत् इन्दु खण्ड विलयमंशुमदिन्दुखण्ड विलयमंशुमदिन्दुखण्ड यन्नागता विलयं विलयं शुम विलयं शुम दिन्दुकण्ड दिन्दु विलयमंशु विलयं विल यन्नागता विलयमंशुमदिन्दुखण्ड विलयमं मम yeah there is a dindu right that's bindu dindu only right okay correct okay vilayamam yeah okay yannagata vilayam no don't say vilayam it is vilayamam so yannagata vilayamam so vilayamam yes, yannagata vilayamam shumadindukanda like that okay yannagata vilayamam shumadindukandha correct यन्नागता विलयमं शुमदिन्दुकण्ठ यन्नागता विलयमं विलयममं no विलयमं mum okay after vilaya it is mum so yannagata vilayamam shumadindukanda okay I'll put that on okay यन्नागता विलयमं शुमदिन्दुकण्ठ यन्नागता विलयमं शुमदिन्दुकण्ठ यन्नागता विलयमं शुमदिन्दुकण्ठ योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् we have to do this again right okay yeah खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुकण्ड यन्नागता विलयमं शुमदिन्दुकण्ठ यन्नागता विलयमं शुमदिन्दुकण्ठ योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलम् दुर्वृत्तवृत्तशमनं तव देवि शीलम् दुर्वृत्तवृत्तशमनं तव देवि शीलम्
रूपं तथैतदविचिन्त्यमतुल्यमन्यैः रूपं तथैतदविचिन्त्यमतुल्यमन्यैः रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वयेत्तम् वैरिष्वपि प्रकटितैव दया त्वयेत्तम् वैरिष्वपि प्रकटितैव दया त्वयेत्तम् दुर्वृत्तवृत्तशमनं तव देवि शीलम् दुर्वृत्तवृत्तशमनं तव देवि शीलम् दुर्वृत्तवृत्तशमनं तव देवि शीलम् रूपं तथैतदविचिन्त्यमतुल्यमन्यैः रूपं तथैतदविचिन्त्यमतुल्यमन्यैः रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वयेत्तम् वैरिष्वपि प्रकटितैव दया त्वयेत्तम् वैरिष्वपि प्रकटितैव दया त्वयेत्तम् केनोपमा भवतु तेस्य पराक्रमस्य केनोपमा भवतु तस्य पराक्रमस्य केनोपमा भवतु तेस्य पराक्रमस्य केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च कार्यतिहारि कार्यति कार्यतिहारि कार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा चित्ते कृपा समरनिष्ठुरता च दृष्टा चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य केनोपमा भवतु तेस्य पराक्रमस्य केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा चित्ते कृपा समरनिष्ठुरता च दृष्टा चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा त्रातं त्वया समरमूर्धनि तेऽपि हत्वा त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् नीतादिवं रिपुगणा भयमप्यपास्तम् नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन्नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा
त्रातं त्वया समरमूर्धनि तेऽपि हत्वा त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तम् नीतादिव रिपुगणा भयमप्यपास्तम् नीतादिवं नीतादिवं रिपुगणा भयमप्यपास्तम् नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन्नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते Okay. Thank you, Sujata ji. Can you do from 23? Yes, Guruji. Shulena pahino. From here on, it is two line shlokas. Shulena pahino devi pahi kadgena chambike. शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके घंटास्वनेन नः पाहि चापज्यानि स्वनेन च. घंटास्वनेन ननः पाहि चापज्जानिस्वनेन च घंटास्वने घंटास्वनेन नः पाहि. घंटास्वनेन नः पाहि. घंटास्वनेन नः पाहि चापज्जानिस्वनेन च घंटास्वनेन नः पाहि चापज्जानिस्वनेन च घंटास्वनेन नः पाहि चापज्जानिस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे. प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां ततेश्वरि. ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे. प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे Ksha and pra are there, right? So pratyam raksha prati. You have to hold the ksha. So raksha pratichyam cha instead of pratyam raksha prati. Pratyam raksha pratichyam cha. That way. Okay. प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां ततेश्वरी. ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते. सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम्. यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके. खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः. करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच ऋषिर्वाच ऋषिर्वाच एवं स्तुतासुरैर्दिव्यैर् एवं स्तुतासुरैर्दिव्यैः एवं स्तुतासुरैर्दिव्यैः
कुसुमैर्नन्दनोद्भवैः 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 अर्चिता जगतां दात्री तथा गन्धानुलेपनैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः धात्री is three is dirgham, so अर्चिता जगतां दात्री Okay. अर्चिता जगतां धात्री तथा गन्धानुलेपनैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर् भक्त्या समस्त्रैर् समस्तैस् त्रिदशैर् समस्तैस्त्रिदशैः ओके भक्त्या समस्तैस्त्रिदशैर् भक्त्या समस्तैस्त्रिदशैर् करेक्ट भक्त्या समस्तैस्त्रिदशैर् दिव्य भक्त्या go ahead भक्त्या समस्तैस्त्रिदशैर् दिव्यैर्धूपैः सुधूपिता दिव्यैर्धूपैस्तु धूपिता दिव्यैर्धूपैस्तु धूपिता दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् again you see प्राह pra is coming right, so you have to hold the ha. Praha prasada sumukhi प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच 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 प्रियतां त्रिदशाः सर्वे यतस्मत्तोऽभिवाञ्छितम् व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् देवावूचुः देवाऊचुः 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 भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते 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 यदयं निहतः शत्रुर् अस्माकं महिषासुरः यदयं निहतः शत्रुरस्माकं महिषासुरः यदयं निहतः यदयं निहतः शत्रु यदयं निहतः शत्रुरस्माकं महिषासुरः यदयं निहतः शत्रुरस्माकं महिषासुरः यदयं निहतः शत्रुरस्माकं महिषासुरः यदयं go ahead यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरि यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदि चापि वरो देयस्त्वयास्माकं महेश्वरि यदि चापि वरो देयस्त्वयास्माकं महेश्वरि संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः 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 यश्च मर्त्यस्तवैरेभिर्
स्वां स्तोष्यत्यमलानने यश्च मर्त्यस्तवैरैभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्तवैरैभिस्त्वां तवैरेभिस् तवैरेभिस् यश्च मर्त्यस्तवैरेभिस् त्वां स्तोष्यत्यमलानने स्तवैरैभिस्त्वां तवैरेभिस् it's ra stavairebis. Okay, so we should join the previous half and the next half. Okay. Let me try. Yascha martyastavair yascha martyastavairaibhis No, you're trying to do a after y, you're trying to add a ir. Don't do that. So yascha martyastavai, that's all. Stavairebis, stavairebis, that's all. Right. Stavairebhis. Correct. Stavairebhis. Yascha martyastavairevhistvam stoshyatyamalānane. Yascha martyastavairevhistvam stoshyatyamalānane. 5 times. Sorry? 5 times. Okay. Yascha martyastavairevhistvam stoshyatyamalānane. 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 Tasya vittaddi vibhavair dhanadharadi sampadam. Tasya vittardi vibhavas. Vibhavair. Tasya vittaddir vibhavair. Tasya vittardi vibhavair. Tasya vittardi vibhavair. Dhanadharadi sampadam. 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 Vridhaye smat prasannatvam bhavetha sarvadhambike. Vridhaye smat prasannatvam bhavetha sarvadambike. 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 Rishiruvacha. Rishiruvacha. Iti prasadita devair jagatorte tatatmanah. Iti prasadita devair Again, jagat. So you have to hold it. Iti prasadita devair. Iti prasadita devair jagatorthe tathatmanah. Iti prasadita devair jagatorthe tathatmanah. Iti prasadita devair jagadorthe tathatmanah. Iti prasadita devair jagatorthe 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 tathatmanah. Tatetyuktva bhadrakali babhuvantarhitan nripa. Tathetyuktva bhadrakali babhuvantarhitan nripa. Tathetyuktva bhadrakali babhuvantarhitan nripa.
तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। इत्येतत् कथितं भूप सम्भूता सा यथा पुरा। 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 देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरी देहात् सा समुद्भूता यथा भवते। पुनश्च गौरी देहात् सा समुद्भूता यथाभवत्। पुनश्च गौरी देहात् सा समुद्भूता यथाभवत्। पुनश्च गौरी देहात् सा समुद्भूता यथाभवत्। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। रक्षणाय च लोकानां देवानाम् उपकारिणी। रक्षणाय च लोकानां देवानामुपकारिणी। रक्षणाय च लोकानां देवानामुपकारिणी। रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ तच्छृणुष्व महाख्यातं मया यथावत् कथया sorry मया मया ख्यातं। I'm sorry तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ श्रीजगदम्बार्पणमस्तु। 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 Okay, this completes the 4th chapter. So if you would have noticed, since you are all initiated in Navakshari, if you notice, you will see the second, I told you the adhyayas, right? The first adhyaya would have ended with Aim Om Shri Jagadambarpanamastu. Now, did you relate? You can map it to the first akshara of Navakshari. Now, similarly, the second adhyaya, although it is the 4th chapter, but adhyaya wise, this is the second adhyaya where Mahalakshmi's Prabhavam is described in 2, 3, and 4. So if you see the 4th chapter, it ends with Hreem Om. So here, Mahalakshmi's Adhyaya completes. When you have started Mahalakshmi's Dhyana Shlokam, Akshastrak Parashum Gadesh, if you would have noticed, we would have started with Om Hreem. If you check, we will have started with Om Hreem. You are ending it with Hreem Om. Shri Jagadamba. So Hreem Om, you have to do it as a part of the shloka itself. Yathavat katayamite Hreem Om Shri Jagadambarpanamastu. It goes like that. So that is why Mahalakshmi's Prabhavam completes with this chapter. So in the next chapter, you will notice, while starting, if you notice, you will notice Om Kleem Rishiruvacha. You will notice. While you end in the 13th chapter, again you will notice Kleem Om Shri Jagadambarpanamastu. So Aim, Hreem, and Kleem, it would have been in Samashti Rupam, it would have been described here. Now, one other question can come to your mind. Generally, Mahalakshmi is represented only as Shreem. Why are you saying Hreem, but why are you saying Hreem as Mahalakshmi? Why are you associating this Bija, Maya Bijam with Mahalakshmi? This question may crop up in your mind. The answer to this question is, again, we have to go to our Shruti. Shruti is the Praman. Hrishchate Lakshmischcha Patnyu. So, in Purusha Suktam, it clearly explains Hrishchate Lakshmischcha Patnyu, which means Hri and Shri are one and the same. So Ha and Shra, they get interchangeably used, rules of grammar. And Hri
Krishchate Lakshmishcha Patnyo means here it describes only Mahalakshmi. That is why Kri is referred to as Mahalakshmi. So with this, we will end this session. Let me stop the recording.